कथं पुनः तदन्नाद्यं प्राणेन आत्मार्थम् आगीतम् इति गम्यते ಅದು ಆತ್ಮಾರ್ಥಂ ಆಗೀತಂ ಇತಿ ಕಥಂ ಗಮ್ಯತೆ ಕಥಂ ಅಂದರೆ ಕೇನ ಪ್ರಮಾಣೇನ ಕೇನ ಲಿಂಗೇನ ಅತ್ರ ಲಿಂಗಂ ಪ್ರದರ್ಶತೆ ಅತ್ರ ಹೇತುಮಾಹ ಯತ್ಕಿಂಚ ಇತಿ ಯತ್ಕಿಂಚ ಯತ್ಕಿಂಚಿತಿತಿ ಯತ್ಕಿಂಚ ಯತ್ಕಿಂಚಿತಿತಿ ಏಕಮೇವ ಯತ್ಕಿಂಚ ಇತಿ ವೈದಿಕ ಪ್ರಯೋಗಃ ಯತ್ಕಿಂಚಿತಿತಿ ಸಾಮಾನ್ಯ ಪ್ರಯೋಗಃ ಯತ್ಕಿಂಚಿತ್ ಅದ್ಯತೆ ತತ್ಸರ್ವಂ ಯತ್ಕಿಂಚಿತ್ ಅದ್ಯತೆ ಇತಿ ಸಾಮಾನ್ಯ ಅನ್ನಮಾತ್ರ ಪರಾಮರ್ಶಃ सामान्य अन्नम न तो किंचित विशेष अन्नम सामान्य अन्नम यत्किंचित अद्यते हि इति हेतौ यत्किंचित हि अद्यते यस्मात् लोके प्राणिभिः यत्किंचित यत्किंच यत्किंचित अन्नम अद्यते भक्षते तत् अनेनैव प्राणेनैव अद्यते यत्किंचित अन्नम अद्यते तत् अनेनैव प्राणेनैव अद्यते न तो इंद्रियेण अन्नम नाद्यते इंद्रियं तु साधनमेव तत्र भोगवशात् इंद्रियं न खादति इंद्रियं तु द्वारमेव एवं खलु आहारं यत् गृह्यते तद् आहारं साक्षात् प्राणायैव गच्छति प्राणेनैव अत्र किञ्चित् व्याकरणमुच्यते अनः इति प्राणस्य आख्या प्रसिद्धा अनः इति प्रा उपसर्गरहितः अनः अनिति अनिति धातु जानासि तत् अनिति इति न ऐ थिंक इल्ले धातु पाठ इदे दृष्ट्वा वक्ष्यामि अनिति प्राणिति टाटा डढाण ततददन अय्यो ಇಲ್ಲಿ ಕೊಟ್ಟೇ ಇಲ್ಲವೇ ಅಂದೋಲ ಅತಿ ಅಧಭಕ್ಷಣೆ ಅಭ್ರ ಅನಿತಿ ಪ್ರಾಣವೇ ಧಾತುವೇ ಕೊಟ್ಟಿಲ್ಲವೇ ಅನಿತಿ ಬಿಕಮ್ಸ್ ಪ್ರಾಣಿತಿ ಪ್ರಾ ಉಪಸರ್ಗ ಅನಪ್ರಾಣನೆ ಕರೆಕ್ಟ್ ಇಲ್ಲಿದೆ ಅನಪ್ರಾಣನೆ ಇತಿ ಅನಿತಿ ದ್ವಿತೀಯ ಗಣಂ ಅನಪ್ರಾಣನೆ अनिति प्राणिति प्राणितः प्राणन्ति अनिति इतः अनन्ति सो अत्र उच्यते अनः इति प्राणस्य आख्या प्रसिद्धा तत् प्राणस्य नाम प्रसिद्धमस्ति किन्तु अनश्शब्दः सान्तोपि अस्ति सकारान्तः अनस्सिति अनश्शब्दः प्रातिपदिका तस्य प्रथमा विभक्ति एकवचनम् अनः एव भवति तदपि अनः अयमपि अनः तत्र कश्चन व्यामोहो जायेत अत एव उच्यते शान्तशब्दः शकटवाची यस्तु अन्यः स्वरान्तः व्यञ्जन स्वरान्तः यत् अन्यः स्वरान्तः अनः इति स प्राणपर्यायः प्राणपर्याय शब्दः अनः अनः अनौ अनः प्राणः प्राणौ प्राणाः इति भवति अनः अनौ अनः प्राणः प्राणौ प्राणाः अनश्शब्दः अनः अनसि अनांसि नपुंसकशब्दः अनः अनसि अनांसि मनः मनसि मनांसि वत् तत् शकटवाचि तत् प्रयोगः कुत्र अस्ति प्रयोगं न जानामि प्रयोगः द्रष्टव्यः कुत्रचित् भवेत् अत एव अत्र प्राणशब्दवाची एव अत्र प्रयुक्तः इति भाष्यकारस्य अभिप्रायः व्याकरणांशं ब्रूते अनन्तरम् अग्रे गच्छामः प्राणेनैव तदद्यते इत्यर्थः यत्किञ्चित् अन्नम् अद्यते तत् अन्येन इन्द्रियेण नाद्यते इन्द्रियं तु साधनमात्रं किन्तु मुख्यभोक्ता तु प्राणः एव अन्नं गृह्णाति अन्नशक्त्या प्राणः वर्धते प्राणः जीवति अन्नं गृहीत्वा प्राणः जीवति किंच न केवलं प्राणेन अद्यते एव अन्नाद्यं न केवलं प्राणेन अन्नाद्यम् इत्युक्ते आद्यम् अन्नम् अशनीयम् अन्यं न केवलम् अद्यते किन्तु तस्मिन् शरीरकारणे
परिणते अन्नाद्य इह प्रतितिष्ठति मंत्रं पश्य यद्दिकिञ्चान्नमद्यते अनेनैव तदद्यते इति प्रथमवाक्यम् इह प्रतितिष्ठति इति अनन्तरं वाक्यं तस्य अर्थमुच्यते न केवलं प्राणः अन्नम् अश्नाति यदेव अद्यते अंद्रे स प्राण एव अश्नाति नान्यः इत्यर्थः यदेव अद्यते तत् प्राणेनैव अद्यते इत्यस्य तात्पर्यम् अशनं तु अन्य प्राणेनैव क्रियते न अन्येन इत्येव अर्थः सर्वमपि अन्नं प्राणेनैव अश्यते प्राणेनैव अद्यते सो तस्य अतः न केवलम् अद्यते प्राणः अन्नमशित्वा किं करोति अन्नकार्य शरीरे प्रतितिष्ठति च सी अन्नम् अश्नाति याव अन्नम् अश्नाति प्राणः शरीरे च तिष्ठति शरीरे च कदा तिष्ठति यावत् अन्नम् अश्नाति तावत् तिष्ठति यदा अन्नं नाद्यते तदा प्राणः शरीरं त्यक्त्वा गच्छति एवं किल जीवनार्थमित्युक्ते प्राणस्य शरीरे अवस्थानार्थम् अन्नमशितव्यं यदा अन्नं न अद्यते तत् स प्राणः शरीरं त्यक्त्वा गच्छति अत एव अत्र पश्चात् तस्मिन् शरीराकार परिणते अन्नाद्ये अन्नाद्य इत्युक्ते आद्य अन्ने अंद्रे अशित अन्ने अन्नाद्यमित्युक्ते अशित अन्ये शरीराकार परिणते तत् अशितम् अन्नं किं भवति शरीराकारेण परिणमते प्राणः अन्नम् अशित्वा किं करोति तद् अन्नं शरीराकारेण परिणमयति परिणामय्य तस्मिन् शरीरे अवतिष्ठते अतएव इह प्रतितिष्ठति प्राणः तस्मात् प्राणेन आत्मनः प्रतिष्ठार्थम् आगीतम् अन्नाद्यं प्रतितिष्ठति इत्युक्ते अन्नं गृहीत्वा स प्राणः शरीरस्य आधाररूपेण स्थित्वा इंद्रियैः अन्नम् अश्नाति शरीरं च पोषयति पुष्णाति इत्यर्थः शरीरं च पोषयति शरीरस्य अवस्थानकारणं भवति अवस्थानम् इत्युक्ते जीवनं शरीरस्य अवस्थानस्य कारणहेतुर्भवति यावत् प्राणो भवति तावदेव अशितम् अन्नं शरीरं गृहीत्वा वर्धते शरीरम् अन्नं गृहीत्वा कदा वर्तते यावत् प्राणो भवति तावदेव वर्धते तावदेव शरीरं जीवति अन्नः अशितम् अन्नं शरीररूपेण परिणमते शरीरस्य पोषकं भवति यावत् प्राणस्तिष्ठति अत एव प्राणः एव पोषकः इति वक्तुं शक्यते तस्मात् प्राणेन आत्मनः प्रतिष्ठार्थं प्राणेन आत्मनः इत्युक्ते प्राणस्यैव आत्मा इत्युक्ते वन्सोन् इत्यर्थः तन्न आत्मनः इत्युक्ते तस्मात् प्राणेन आत्मनः प्रतिष्ठार्थम् इत्युक्ते तस्य प्रतिष्ठार्थं तस्य आत्मनः आत्मशब्दः अत्र प्राणं सूचयति प्राणवाचकः अतएव प्राणेन आत्मनः प्रतिष्ठार्थं कुत्र शरीरे प्रतिष्ठार्थम् आगीतम् अन्नाद्यम् इति गम्यते सी यदेव अन्नम् अद्यते तदन्नम् अत्तम् अशितं किमर्थं प्रतिष्ठार्थं शरीरस्य पोषणार्थम् आगीतम् अन्नाद्यं यद्यपि प्राणेन अन्नादनम् अदनम् इत्युक्ते अशनं यदपि प्राणेन अन्नादनं तदपि प्राणस्य प्रतिष्ठार्थमेव प्राणं गृह्णाति किन्तु न आत्मनः पोषणार्थं न तदपि पुनः शरीरस्य पोषणार्थमेव प्राणः अन्नम् अश्नाति किमर्थं शरीरे प्रतिष्ठार्थं शरीरस्य पोषणार्थं च प्रतिष्ठार्थमेव प्रतिष्ठार्थमिति तृतीयं टिप्पणमस्ति आनन्दगिरिणा उक्तं तेन वागादयोपि प्रतिष्ठिता भवन्ति इत्यर्थः प्राणः शरीरे प्रतिष्ठति इत्युक्ते
अन्नं गृहीत्वा शरीरे प्रतिष्ठति न केवलं प्राणः इन्द्रियाण्यपि प्रतिष्ठन्ति इन्द्रियाणामपि प्रतिष्ठार्थं प्राणस्यैव सहायो अस्ति प्राणस्य साहाय्येनैव इन्द्रियाण्यपि तिष्ठन्ति कुतः इन्द्रियाणि सूक्ष्मशरीरे भवन्ति अन्तर्भवन्ति यदा प्राणः शरीरे तिष्ठति इन्द्रियाण्यपि तिष्ठन्ति यदा प्राणः निर्गच्छति इन्द्रियाण्यपि प्राणेन सह निर्गच्छन्ति अतएव न केवलं प्राणस्य प्रतिष्ठार्थं किन्तु इन्द्रियैः सह प्रतिष्ठार्थम् अत्र आनन्दगिरिणा उच्यते तेन वागादयोपि प्रतिष्ठिता भवन्ति इति आनन्दगिरिवाक्यम् तदपि प्राणस्य प्रतिष्ठार्थं यदपि प्राणेन अन्नादनं तदपि प्राणस्य प्रतिष्ठार्थम् इत्युक्ते इन्द्रियैः सह प्रतिष्ठार्थम् इति इन्द्रियैः सह इति योजनीयम् इति न वागादिष्विव कल्याणासङ्गज पाप्मसम्भवः प्राणे अस्ति एवं प्राणः अन्नमशित्वा शरीरस्य पोषणार्थम् इन्द्रियाणां प्रतिष्ठार्थं शरीरस्य पोषणार्थं ಇದು ಏನೋ ಬರ್ತಾ ಇದೆ ಅರ್ಥವಾಗ್ತಾ ಇಲ್ಲ ಟ್ರ್ಯಾಕ್ಟರ್ ಮತ್ತೆ ಟ್ರ್ಯಾಕ್ಟರ್ ಪವರ್ ಮೋಟರ್ ಆನ್ ಮಾಡೇ ಇರ್ತಾನೆ ಇಲ್ಲಿ ಆ ವಾಸನೂ ಬರ್ತಾ ಇದೆ ಡೀಸೆಲ್ ವಾಸನ ಹೋಯ್ತು अत्र प्राणस्य निस्वार्थता अस्ति अनेन किं सिद्ध्यति प्राणस्य निस्वार्थता अस्ति यद्यपि आत्मार्थं गायति इत्युक्ते अन्नं गृह्णाति आत्मार्थं गायति किन्तु तत् आत्मार्थं गीतं सर्वम् अन्यस्मै उपकाराय एव भवति किन्तु वागादिदेवाः किमकुर्वन् उभयता विभज्य आत्मार्थं कल्याणतमम् अगायन् अन्यस्मै यजमानाय किञ्चित् अगायन् यजमानाय किञ्चित् गीत्वा अवशिष्टं कल्याणम् आत्मने एव आगायन् अतएव एवं स्वार्थवशात् एवं स्वार्थकारणात् ते पाप्म आसंगिनो अभूवन् पाप्मसम्बन्धिनो पाप्मना संयुक्ताः अभूवन् अत्र तु वागादिषु इव कल्याण आसंगज पाप्म असम्भवः कल्याण आसंगज इत्युक्ते कल्याणमित्युक्ते आत्मार्थमेव आसंगः आत्मकल्याण आसक्तिः आत्मकल्याण आसक्तिः इन्द्रियाणाम् आसीत् किन्तु इन्द्रियाणि नावगच्छन्ति इन्द्रियाणि यदि अन्नमश्नन्ति तेन इन्द्रियाणि न जीवन्ति प्राणस्य शक्त्या एव जीवन्ति चक्षुः दर्शनेन जीवति किम् चक्षुः केन जीवति प्राणात् अन्नं गृहीत्वा जीवति चक्षुः दर्शनेन न जीवति श्रोत्रं श्रवणेन न जीवति वाक् भाषणेन न जीवति भाषणं तु तस्य कार्यमेव किन्तु जीवनं प्राणसकाशादेव जीवशक्तिं गृह्णाति प्राणशक्तिं गृह्णाति अतएव तत् आत्मार्थम् इन्द्रियाणि न गृह्णीयुः प्राणार्थमेव दद्युः प्राणस्तु गृहीत्वा आत्मार्थं न गृह्णाति किमर्थं गृह्णाति प्राणः अन्नं गृहीत्वा पुनः शरीरे अवस्थानाय इन्द्रियाणाम् अवस्थानाय उपकरोति इन्द्रियाणाम् अवस्थानाय देहस्य रक्षणाय तदन्नम् उपकरोति अतएव तत्र पाप्मदोषो नास्ति पाप्मसम्भवो प्राणे नास्ति पाप्मसम्भवः इत्युक्ते पाप्मसम्बन्धस्य साध्यता सम्भवो नास्ति इति शुद्धम् अनेन किं सिद्धं भवति सप्तममन्त्रस्य शीर्षिकां पठामि प्राणस्य आत्मकृते अन्नस्य आगानं प्राणस्य संघातपोषकत्वं तृतीयगुणः प्राणस्य अत्र संघातपोषकत्वम् अभूत् एवं किल प्राणस्य संघातपोषकत्वम् अभूत् इक अनन्तरम् 18 मन्त्रे प्राणेन वागादीनां भरणं वागादीन् पोषयति तत्र भरणमित्युक्ते
तत्र पोषणमेव इतोपि किञ्चित् विस्तरेण वदति ಅಂದರೆ न केवलं पोषणं किञ्चिदपि अन्यगुणाः अपि सन्ति अत एव भरणम् इति पृथक् उक्तं स्वयं देहे प्रतिष्ठति स्वयं देहे प्रतिष्ठति इति पूर्वमुक्तम् अधुना तदेव प्रतिष्ठा शरीरेन्द्रियाणां पोषणमपि भवति न केवलं देहस्य आधारत्वेन तिष्ठति तत् पुष्णाति च इति अत्र प्राणस्य भर्तृत्वादिगुणम् इति तत्र अष्टादशमन्त्रे भर्तृत्वादिगुणाः उच्यन्ते अनन्तरे अतिरिक्तं गुणम् अथवा तदेव गुणं तृतीयगुणमेव तत्र सङ्घातपोषकत्वगुणमेव किञ्चित् विस्तरेण उच्यते सङ्घातपोषकत्वगुणं किञ्चित् विस्तरेण उच्यते किमपि अन्योपि गुणः अत्र योज्यते श्रेष्ठत्वं न केवलं पोषको भवति श्रेष्ठो भवति पुरोगन्ता भवति इति अन्यद् गुणमपि योजयति अत्र अन्यमपि गुणं योजयति अनन्तरञ्च तदुपासनफलमुपदिशति अनन्तरं तस्य उपासनफलमपि उपदिशति अत एव अष्टादशमन्त्रं तं देवा अब्रुवन् देवाः वदन्ति एतावद्वा इदं सर्वं यदन्नं तदात्मने आगासीः अन्वयं मन्त्रम् उभयमपि पठामि अन्वयं ब्रूते ते वागादयः देवाः यदिदमन्नमस्ति तत्सर्वम् एतावदेव अस्ति ಅಂದರೆ यदिदमन्नमस्ति तत्सर्वं प्राणेन यदद्यते तावदेव अस्ति तत्सर्वम् आत्मने आगासीः ಅಂದರೆ यदिदमन्नम् अन्येन न आगीतं अन्येन न अशितं यदिदमन्नमस्ति तत्सर्वं भवानेव अश्नाति नान्यः अशिता नान्यः अत्ता अन्यः अत्ता नास्ति अन्यः अशितृ नास्ति अशिता नास्ति तत्सर्वम् आत्मने आगासी इत्युक्ते अदे गै गायति धातोः आगायत् इत्युक्ते आगासीत् आगासिष्टाम् आगासिषुः इति लुङ् अयरिस्ट् आगासीत् आगासिष्टाम् आगासिषुः आगासीः इति दट् मध्यमपुरुष एकवचनम् आगायत् इति लङ् रूपः आगासीत् आगासिष्टाम् आगासिषुः इति अन्यद् रूपं तत्सर्वम् आत्मने आगासीः अशितवानसि किन्तु अनु अनन्तरं अस्मिन् अन्ये न आभजस्व तदात्मनः आगासि इति मन्त्रं पठामि अनु इत्युक्ते तत्पश्चात् तदनुसृत्य अनन्तरम् इत्यर्थः अनु नो अस्मिन्नन्ये आभजस्वेति नो ಅಂದರೆ अस्मान् अस्मिन् अन्ये आभजस्व अन्वयं पठामि अनु अनन्तरम् अस्मिन् अन्ये तत्र अस्ति अस्मिन् अन्ये ಅಂದರೆ अस्मिन् अन्ये यद् भवता अशितम् अन्नं तत् देवाः वदन्ति प्राणं वदन्ति यद् भवता अन्नम् अशितं तस्मिन् अन्ये नः आभजस्व इत्युक्ते अस्मान् आभजस्व इति वैदिकप्रयोगः आभाजयस्व इति भवेत् आभाजयति इत्युक्ते अस्मिन् अन्ये अस्मान् आभाजयस्व इति अस्मान् योजय इत्यर्थः अत एव भागिनः कुरु इति मयोक्तम् अन्वये आभाजयति इत्युक्ते भागिनं करोति भागिनः करोति ಅಂದರೆ ನಮ್ಮನ್ನು ಸೇರಿಸ್ಕೋ ಇತ್ಯರ್ಥ अस्मिन् अन्ने ಆ ಅನ್ನದಲ್ಲಿ ನಮ್ಮನ್ನು ಸೇರಿಸ್ಕೋ ಆಭಾಜಯಸ್ವ ಇತ್ಯುಕ್ತೆ ಭಾಗಿನಃ ಕುರು अस्मानपि योजय इति प्राणम् अब्रुवन् इत्युक्ते प्रार्थयन् तदा प्राणः मन्त्रं पठामि ते वैमाभिसंविशत इति तदा प्राणः किम् अवोचत् अन्वयं पठामि तदा प्राणः ते प्राणः किं ब्रूते अस्मान् आभजस्व यद् अन्नम् अशितं त्वया
तव तव अशितान्ये अस्मानपि योजया भागिनः कुरु इति प्रार्थिते सति प्राणः किं ब्रवीति అంటే మయా అన్నం దాతవ్యం నా యూయమేవ ఆగత్య మయి సమ్మిలస్వ ఇది బ్రూతే సి అభిసంవిశత తే వై మా అభిసంవిశత మంత్రం మా అభిసంవిశత మా అభిసంవిశత ಓ ಇದೇನಪ್ಪ ಇಲ್ಲ ಏನಾಯ್ತು ಇದಕ್ಕೆ ಇದೇ ಅಲ್ಲವೇ మరి ಇದು ಓ ಏನೋ ಆಯಿತು ಇದೇಕಾಗ್ತದೆ ಐ ಡೋಂಟ್ ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್ ಓ ಇದು ಇಂಗ್ಲೀಷ್ಗೂ ಬಂದುಬಿಟ್ಟಿತ್ತು ಏಕೆ ಅಕಸ್ಮಾತ್ ಇಂಗ್ಲೀಷು ಅಯ್ಯೋ ರಾಮ ಈಗಲೇ ಮಾಡಿದ್ದೀನಿ ಮತ್ತೆ ಮಾಡಬೇಕು ಇದೇನು ಕೆಲವು ಅರ್ಥವೇ ಆಗಲ್ಲ ಇಲ್ಲಿ ಅನ್ವಯ ಪಠಾಮಿ अस्मिन् अन्ने नः आभजस्व इति प्रार्थिसेत् इति प्रार्थिते सति तैः प्रार्थिते सति तदा प्राणः अवोचत् ते यूयं ते ಅಂದರೆ ಅವರು ते इत्युक्ते यूयम् एव अर्थः ते यूयं वै मा अभिसंविशत इति अब्रवीत् ते मा इत्युक्ते मां यूयं मयि संविशत मां प्रविशत संविशत इत्युक्ते संवेशनम् इत्युक्ते प्रवेश एव मयि संविशत मयि संवेशनं कुरु इत्युक्ते प्रवेशं कुरु मदन्तर्भूत मयि अरे ಇದು ಏನಪ್ಪ ಏನು ಮಾಡಿದ್ರೆ ಸಂಸ್ಕೃತ ಏಕೆ ತಗೊಳ್ತಾ ಇಲ್ಲ ಅಯ್ಯೋ ರಾಮ ಮಾಡ್ತೀನಿ ಬಿಡುತ್ತದೆ ಈಗ ಬಂತು मा अभिसंविशत मयि अभिसंविशत ते देवाः इति अनन्तरं मन्त्रं पठामि तथेति तं समन्तं परिण्यविशन्त तथेति उक्त्वा तदा प्राणाः ते देवाः तथा इति उक्त्वा अस्तु तथैव करिष्यामः इति उक्त्वा तस्य समन्तं परिण्यविशन्त तस्य इत्युक्ते प्राणस्य समन्तम् इत्युक्ते सर्वस्मात् फ्रम् आल् डैरेक्षन्स् परितः परिण्यविशन्त परिणी अविशन्त इति परिणी अविशन्त ಅಂದರೆ परितः आगत्य इत्युक्ते सर्वदिक्षु सर्वेभ्यः दिग्भ्यः आगत्य तत्र न्यविशन्त इत्युक्ते प्रविष्टाः इत्यर्थः तस्मात् मंत्रं पठामि तस्मात् यदनेन अन्नमत्ति तेन एतास्तृप्यन्ति तस्मादेव कारणात् अनेन प्राणेन प्राणद्वारेण लोकः यदन्नमत्ति अत्र मंत्रं पश्य यदनेन अन्नमत्ति इति कर्तरिप्रयोगः एक्टिव् वैस् प्रयुक्तः अत एव लोकशब्दः योजनीयः अनेन प्राणेन इत्युक्ते प्राणद्वारेण लोकः यदन्नमत्ति तेन एताः देवाः तृप्यन्ति देवाः कथं तृप्यन्ति साक्षात् अन्नाशनेन न तृप्यन्ति अन्नं यदा प्राणः अश्नाति तत् प्राणः अशित्वा तत् प्राणशक्तिम् इन्द्रियेभ्यः देहाय ददाति तदैव एते देहः इन्द्रियाणि च तृप्यन्ति देवानां देहस्य इन्द्रियाणां च साक्षात् तृप्तिर्न भवति प्राणं गृहीत्वा प्राणात् अतएव प्राणेन उक्तं यत् मयि संविशत नीवु प्राणे संयुक्ताः भवन्तु मयि प्राणे यूयम् इन्द्रियाणि अथवा इन्द्रियाधिष्ठितदेवाः मयि संविशन्तु तेन देवाः कथं तृप्यन्ति ईश्वरस्य आराधनेन अन्ये देवाः तृप्यन्ति ईश्वरस्यैव आराधनेन अन्ये देवाः अपि तृप्यन्ति एवमर्थः द्वितीयभागः अस्यैव मन्त्रस्य एवगं हवा एनगं स्वा अभिसंविशन्ति मंत्र पठितः अनन्तरं मंत्रवाक्यं पठितम् अधुना इदु किमुच्यते अन्वयं पठामि यः प्राणं एवं वेद तस्य उपासनस्य फलमुच्यते अत्र भर्ता स्वानां भवति वाक्यद्वयं
संयुज्य पठितव्यम्। एवं हवा येनं स्व अभिसंविशन्ति, एवं ते अभिसंविशन्ति। अनन्तरं भर्ता स्वानां श्रेष्ठः पुरगन्त सि य एवं वेद अत्र अस्ति पश्य। भर्ता स्वानां श्रेष्ठः पुरयेता भवति अन्नादोऽधिपति एवं वेद। यः एवम् उपास्ते, एवं देवानां कथा उक्ता आख्यायिका। अत्र तस्य फलमुच्यते यः कश्चन मादृशः अस्मादृशः, यः कश्चन अस्मादृशः उपासकः एवम् उपासनां करोति, य एवं वेद इत्युक्ते य एवम् उपास्ते, यः एवं प्राणम् वेद इत्युक्ते उपास्ते इत्यर्थः। यः एवम् उपास्ते तस्य किं भवति? एवं प्राणं यथा वागादयः आश्रयन्ति, प्राणं यथा वागादयः आश्रयन्ति एवं तथा वै एनम् उपासकं स्वाह ज्ञातयः अभिसंविशन्ति आश्रयन्ति। मंत्रे किमस्ति? एवं हवा एनं स्वा अभिसंविशन्ति। स्वाह इत्युक्ते ज्ञातयः, दायादाः। पूर्वकाले दायादाः आसन्, येषु कालेषु दायादाः न सन्ति, किन्तु तस्य अनुयायिनः, तस्य समाजः, हिज ओन् ग्रूप ऑफ पीपल, हिज ओन् फ्रेंड सर्कल, हिज ओन् सर्कल ऑफ फ्रेंड्स। पूर्वकाले दायादः आसन्, येषु दिनेषु दायादः न सन्ति, किन्तु तव तम अभीष्ट स्वकीय अभीष्ट जनाः सन्ति। whomever you feel as your own circle, इत्युक्ते स्वकीय परिजनाः सन्ति। स्वकीय परिजनाः युवर् आफीस् वा अथवा कार्यालयं वा गृहे वा ये युष्मज्जनाः सन्ति ते सर्वे इत्यर्थः। स्वाह इत्युक्ते स्वाह जनाः एनम् उपासकम् अभिसंविशन्ति, अन्ते स्वयं प्राणवद् भवति। अयम् उपासकः यदा प्राणम् उपास्ते स्वयं प्राणवद् भवति, अन्ये तस्य अनुयायिनो भवति, अंद्रे ही बिकम्स ए लीडर इत्यर्थः। स नेता भवति, अन्येषां पोषको भवति। ही बिकम्स ए रिच मैन, रेस्पेक्टेबल मैन, धनिकः आदरणीयो समाजे भवति, अन्ये जनाः एतम् आश्रयन्ते इत्यर्थः। अभिसंविशन्ति इत्युक्ते अन्वये उक्तं मया, अभिसंविशन्ति इत्युक्ते आश्रयन्ति। एनम् उपासकं स्वकीय जनाः, स्वकीय अनुयायिनः एतम् आश्रयन्ति। अंद्रे अस्य तात्पर्यमिदमस्ति अनेक जनानाम् अयं नेता पोषको भवति इत्यर्थः। अनेक अस्य अनुयायिनो भवन्ति अंटे ही ओपन्स वन ट्रस्ट आर इन्स्टिट्यूशन, ಒಂದು ಸಂಸ್ಥೆ ಶುರು ಮಾಡ್ತಾನೆ, ಅನೇಕ ಜನರಿಗೆ ಊಟ ಕೊಡ್ತಾನೆ, ಫಾಲೋವರ್ಸ್ ಆಗಿ ಬಿಡ್ತಾರೆ, ಈ ಬಿಕಮ್ಸ್ ಎ ಲೀಡರ್ ಆಫ್ ಮೆನಿ ಪೀಪಲ್ ಎಂದು ಅರ್ಥ। अनेकेषाम् अयं नेता भवति, पोषको भवति, जनाः एनम् आश्रयन्ति, जनाः एनम् आश्रयन्ति, पोषणं प्राप्नुवन्ति च इति। सः स्वानां भर्ता भवति, मंत्रे उच्यते भर्ता स्वानां भवति। अन्वयं पठामि। सः स्वानां भर्ता भवति, भर्ता इत्युक्ते पोषकः। स्वानां अत्र पुनः पठामि। स्वानां पोषको भवति, किम् अन्यो भवति? श्रेष्ठो भवति, पुरयेता भवति। मंत्रे अस्ति श्रेष्ठः पुरयेता, श्रेष्ठो भवति। श्रेष्ठ अन्ते ही बिकम्स ए स्पेशल पर्सन, नॉट एन ऑर्डिनरी। अन्येभ्यः किंचित विशिष्ट पुरुषो भवति। सी यदा अन्यान् पोषयति, अन्ये अस्य आदरं कुर्वन्ति, विशिष्ट पुरुषो भवति, श्रेष्ठ पुरुषो भवति। मंत्रे अन्वये पठामि। श्रेष्ठो भवति, भाष्ये विस्तरेण वक्ष्यते श्रेष्ठत्वं कस्मिन् विषये श्रेष्ठत्वं तत्र भाष्ये उच्यते। पुरयेता, पुरयेता इत्युक्ते पुरः इत्युक्ते अग्रे, एता इत्युक्ते गन्ता। अन्वये उक्तम् अतएव अग्रतः गन्ता। अग्रतः गन्ता इत्युक्ते सर्वकार्येषु अग्रे गच्छति इति। अंद्रे नूतन कार्याणि आरभन्ते, नूतन कार्याणाम् आरम्भे अयम् अग्रे गन्ता भवति, लीडर भवति, नेता भवति, अग्रे गन्ता। सी पोषको भवति, भर्ता इत्युक्ते पोषकः, श्रेष्ठो भवति, अंड पुरो गन्ता भवति, अग्रतः गन्ता। न केवलं तत् अन्नादो भवति,
अन्नादः मन्त्रे अस्ति एवं अन्नादो अधिपतिः मन्त्रे अस्ति अन्वये पठामि अन्नादो भवति ಅಂದರೆ गुड ईटर् सुष्ठु भक्षकः सुष्ठु भक्षको भवति अत्ता भवति सुष्ठु कथं भवति निरोगो भवति यो रोगरहितः स्वयं अन्नम् अशितं जीर्णयितुं शक्नोति अशितं जीर्णयितुं शक्नोति तदा उत्तम अत्ता उच्यते सुष्ठु अत्ता निरोगो भवति इत्यर्थः कदाचित् धनिको भवति अन्नम् अशितुं न शक्नोति किन्तु अयम् अन्नम् अशित्वा जीर्णयितुं शक्नोति अधिपतिः भवति सर्वेषाम् अधिपतिः पोषको भवति इति य एवं यवुः एवं वेद ओके यवुः अत्र पश्य अन्ये गुणाः अपि अत्र योजिताः सी फलकथनकाले फलोपन्यासकाले अयं स्वानां भर्ता इति पूर्वमुक्तमेव कुत्र पूर्वस्मिन् मन्त्रे प्रतितिष्ठति इति प्रतितिष्ठति इत्युक्ते पोषको भवति इत्यर्थः किन्तु तत्र स्पष्टं नोक्तं तदेव 18 मन्त्रे अयं पोषको भवति अत एव देवाः अपि आत्मनि प्रविशन्ति अनन्तरं न केवलं प्रविशन्ति प्राणः इन्द्रियाणां श्रेष्ठो भवति इन्द्रियाणां पुरोगन्ता भवति अग्रे गन्ता भवति अन्नादो भवति अधिपति भवति एवं केचन अन्येपि गुणाः अत्र योजिताः अत एव भर्तृत्वादिगुणत्वम् इति भर्तृत्वं श्रेष्ठत्वं पुरोगन्तृत्वम् इत्यादिकम् अन्येपि गुणाः अत्र योजिताः एते अपि उपासनार्थम् उपयुज्यन्ते यद्यपि साक्षात् गुणानां वर्णनकाले गुणाः नोपन्यस्ताः किन्तु फलोपन्यासकाले कतिपय अन्येपि गुणाः अत्र योजिताः ಸಮಯ ಅಭೂತಪ್ಪ ಓಕೆ ಅದರಿಂದ ಈ ಗುಣಗಳು ಆಲ್ಸೋ ಏತೇಪಿ ಗುಣಾः ಫಲಕಥನಕಾಲೆ ಉಕ್ತಾः ಗುಣಾः अपि उपासनार्थं योजयितव्याः उपासने योजयितव्य अत एव मया उक्तम् एतदपि अतिरिक्तो गुणः इति अनन्तरम् एतत् समापयामि श्वः एव वक्ष्यामि अद्य विलम्बो जातः आरम्भे एव समयः जातः श्वः वक्ष्यामि अस्तु ओम शान्तिः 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 नमस्कार।